ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिगं तौष्टूयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्यस्य ग्रन्थस्य अदादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे सर्वादौ तावत् अदभक्षणे इति धातुः अस्माभिः पठितः। अस्य धातोः तत्र अत्ति अत्तः अदन्ति इत्यादीनि रूपाणि दृष्टानि। ततः नाम येषां रूपाणां साधनाय तत्र शप् इति विकरणप्रत्ययः यः भवति तस्य विकरणप्रत्ययस्य लोपः भवति। तदर्थञ्च अदिप्रभृतिभ्यः शपः इति सूत्रम् अस्माभिः पठितं। ततः लिटि विकल्पेन घस्लादेशविधायकं सूत्रं लिट्यन्यतरस्याम् इति पठितम्। अदो घस्ल वा स्यात् लिटि इति तस्य अर्थः दृष्टः। ततः तत्र जघास इत्यादीनि रूपाणि साधितानि। द्विवचने तु जक्षतुः जक्षुः तत्र गमहनजनखनकसाम् इत्यादिना सूत्रेण उपधालोपः तस्य चर्विधिं प्रति स्थानिवद्भावनिषेधः घस्य चर्त्वं शाजिवजिगजीनाञ्चेत्यनेन षत्वे सति जक्षतुः जक्षुः इति रूपद्वयं साधितम्। ततः जघसित् घस्लादेशाभावपक्ष आद आदतुः इत्यादीनि रूपाणि, अत्ता अत्स्यति इत्यादीनि रूपाणि चापि दृष्टानि। लोटि तावत् हुझल्भ्यो हेर्थिः इति सूत्रं दृष्टं। होः झलन्तेभ्यश्च हेः धीः स्यात् इति सूत्रस्य अर्थः पठितः। अद्धिः अत्तात् अदानि इत्यादीनि रूपाणि च दृष्टानि। ततः अधः सर्वेषाम् इति उदाहरणम् इति सूत्रम् अग्रे पठितम्। लङादिषु कश्चन विशेषः एतेन विहितः। तस्य अर्थः दृष्टः। अधः परस्य अप्रक्तसार्वधातुकस्य अडागमः स्यात् सर्वमतेन इति। आदत् आत्ताम् आदन् आदः आत्तम् आत्ता आदम् आद्व आद्मा अद्यात् अद्याताम् अद्युः अद्यास्ताम् अद्यासु इति आशीलिङ्गन्तानि रूपाणि उक्त्वा तदनन्तरं लुङि कश्चन विशेषः दृष्टः। लुङि सनोर्घस्ल् अत्रापि अधः घस्ल् इति आदेशः लुङि सनि च परतः भवति इत्युक्तं। लिदित्वात् अङ् भवति इति च उक्तम्। अतः अघसत् इत्यादीनि रूपाणि साधितानि। ततः अस्य लृङि अपि रूपाणि उक्तानि। ततः हनहिंसागत्योः इति अग्रिमः धातुः अस्य अदादिगणस्य अस्माभिः पठितुमारब्धः। तत्र अणत्वविशेषः अपि स्मारितः प्रणिहन्ति इति। किञ्च तत्र हन्ति इति रूपं साधितं द्विवचने बहुवचने च। तत्र विशेषः कश्चन पठितः। अनुदात्तोपदेशवनतितनोत्यादिनाम् अनुनासिकलोपो झलिक् इति इत्यनेन द्विवचने तत्र झलिक् इति परतः तसि परतः तत्र नाम अनुनासिकलोपः दृष्टः। हतः इति रूपं बहुवचने च घ्नन्ति इति रूपं साधितम्। अनुनासिकलोपो अनुदात्तोपदेशवनचतुनोत्यादिनाम् इत्यत्र विशिष्टः कश्चन अर्थः अपि सिद्धान्तः दृष्टः। यत् अनुनासिकः इति लुप्तषष्ठीकं पदं भवति, वनतीतरेषां विशेषणं च इदं भवति इति भावः इति। ततः अग्रे वमोर्वा इति सूत्रं णत्वविषये विशेषेण पठितम्। उपसर्गस्थान्निमित्तात् परस्य हन्तेर्नस्य अणो वा स्यात् वमयोः परयोः। ततः प्रहण्मि प्रहन्मि प्रहण्वः प्रहण्मः प्रहण्वः प्रहण्मः प्रहण्मः प्रहण्मः
इत्यादीनि उदाहरणानि च साधितानि। तत्र लिटि तु जघान जघ्नतु जघ्नुः होहन्तेन निन्नेषु इत्यनेन कुत्वं स्मारितं। ततः अभ्यासाच्च इति सूत्रं पठितम्। अभ्यासात् परस्य हन्तेरहस्य कुत्वं स्यात् जघनितजगन्ध इति इदं च रूपं लिटि दृष्टम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। जघ्नतुरिति गमहन इत्युपधा लोपे होहन्तेः इति कुत्वं स्थलिभारद्वाजनियमादिडविकल्पे जहनिथ जहन्थ इति स्थिते णितप्रत्ययपरत्वाभावां नकारत् परत्वाभावाच्च होहन्तेषु इति कुत्वा प्राप्तौ अभ्यासाच्च होहन्तेः इत्यनुवर्तते। चजोः कुघ्ण्यतोः इत्यतः कुग्रहणं च तदाह अभ्यासात् परस्य इत्यादिना जघनिथ जगन्थ इति इडभावे नस्यां स्वारपरसवर्णौ जघ्नतुः जघ्न जघान जघन जघ्निव जघ्निम इति इमानि च उदाहरणानि तत्र पठितानि। एवञ्च लिटलकारं यावत् अस्माभिः हन् धातोः रूपाणां तत्र पठनं कृतम्। अधुना तावत् तत्र अग्रे लुट् लकारः भवति। लुट् आरभ्य रूपाणि अस्माभिः द्रष्टव्यानि वर्तन्ते। एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयम् अदादिप्रकरणस्य अस्माकं क्रमे प्रथमः पाठः सम्पन्नतां गतः। अधुना तावत् अदादिप्रकरणस्य द्वितीयः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र लुटः एकं रूपं मूले प्रदत्तं वर्तते, हन्ता। अतः अन्यानि रूपाणि हन्ता, हन्तारौ, हन्तारः, हन्तासि, हन्तास्थः, हन्तास्थ, हन्तास्मि, हन्तास्वः, हन्तास्मः इति लुट्लकारः भवति। ततः अग्रिमः लकारः भवति लृट्लकारः। तत्र उच्यते लृटि स्ये इण्निषेधमाशङ्क्याः ऋद्धनोः इति। ऋद्धनोः से इति इट् इत्युक्तं खलु मूले। अतः कथं रूपाणि? रूपं मूले एकं दत्तमस्ति, किं? हनिष्यति, हनिष्यति, हनिष्यतः, हनिष्यन्ति, हनिष्यसि, हनिष्यथः, हनिष्यथ, हनिष्यामि, हनिष्यावः, हनिष्यामः। अग्रे लोटः रूप प्रथमपुरुषस्य कानिचन रूपाणि उक्तानि सन्ति मूले। हन्तु हन्तु हतात् घ्नन्तु। तर्हि कथं सर्वाणि रूपाणि कथं? प्रथमपुरुषे हन्तु हतात्, हतात् अर्थात् तुह्योस्तातङ्गांशेषेण्यत्रस्य हन्तु इत्यत्र एरुः इति विशेषः। हन्तु हतात् हतां घ्नन्तु इत्येवं खलु। द्विवचने हतामिति रूपं, बहुवचने घ्नन्तु। घ्नन्ति इति जानीमः, एरुः इति विशेषः, तावदेव घ्नन्तु। मध्यमपुरुषे तु कश्चन विशेषः उच्यमानः वर्तते। व्याख्याता कथयति हन् हि इति स्थिते उझल्भ्यो हेर्धिः इति धित्वे प्राप्ते सूत्रमारभ्यते। हन्तेर्जः इत्यस्ति। हन्तेः इति षष्ठ्यन्तं पदं भवति, जः इति प्रथमान्तं भवति। सम्यक्। शाहौ इत्यस्मात् सूत्रात् व्याख्याता कथयति शाहौ इत्यतः हौ इत्यनुवृत्तिम् अभिप्रेत्य शेषपूर्णेन सूत्रं व्याचष्टे हौ परे इति। हौ परे किं भवति? हन्तेः जः भवति, नाम हन् धातोः ज इति आदेशः भवति। कथयति व्याख्याता कृते जादेशे अतो हेः इति हेर्लुकमाशङ्क्याः आभीयतया इति। नाम अयम् अनेकालादेशः वर्तते। जकाराकारसङ्घातरूपः अयम् आदेशः वर्तते। कथयति आभीयतया जस्य असिद्धत्वात् हेः नलुक् इति। खलु हुझल्भ्यो हेर्धिः इत्यनेन
नैव अतो हेः इत्यनेन लुक् न भवति। कुतः? यतोहि असिद्धवदत्राभात् समानाश्रये कर्तव्ये तद असिद्धं स्यात् इत्युक्तं खलु। अतः अत्र जादेशः असिद्धः वर्तते। असिद्धः अस्ति चेत् अदन्तत्वं न लभ्यते। अदन्तत्वाभावे नकारान्तत्वमेव असिद्धत्वात् वर्तते। नकारान्तत्वे सति तु तत्र हुझल्भ्यो नैव अतो हेः इत्यनेन सूत्रेण हेर्लोपः न भवति इति भावः। सम्यक्। तर्हि हन् सि सेर्ह्यपि च हन् हि हन्तेर्जः हन् ह्यादेशानन्तरं हन्तेर्जः ज हि जहि इति रूपं भवति। सम्यक्। पक्षे हतात् इति तु भविष्यत्येव। तदकथिति व्याख्यातः। हतात् हतं हता इति मध्यमपुरुषः लोट्लकारे। हनानि इति उत्तमपुरुषः। मूले उत्तमपुरुषस्य सर्वाणि रूपाणि उक्तानि सन्ति। व्याख्यातः कथयति आटः पित्वेन ङित्वा भावान् नोपधः लोप इति भावः। सम्यक्। आडुत्तमस्य पिच्च इति खलु उच्यते। अतः उपधः लोपः न भवति गमः न जन इत्यादिना। सम्यक्। अतः हनानि हनाव हनाम इति इमानि रूपाणि भवन्ति। सम्यक्। अहन् इति लङ्लकारस्य रूपं कथयति लङस्तिपिः इतश्च इति इकारलोपे संयोगान्तस्य लोपे इति सकारलोपः न्याय्यत्वात् हल्ङ्यादिलोपो वा अत्र वक्तव्यः इति भावः। अहन् अहताम् अघ्नन् इति रूपं कथयति। एवं खलु। ततः इति तु तत्र प्रथमपुरुषस्य इमानि रूपाणि भवन्ति। मध्यमपुरुषस्य एकवचने अपि अहन् इत्येव रूपम् अत्र भवति। अतः अहन् अहतम् अहता इति मध्यमपुरुषः। अहनम् अहन्व अहन्म अहनम् इत्यत्र कथयति विशेषः व्याख्यातः विशेषं कथयति अहन्व अहन्म इति। ततः अग्रे कथयति झलादिपरगत्वाभावान् नोपधः दीर्घः क्व अहन्व अहन्म इत्यत्र इति भावः। नैव अहनम् इत्यत्र एवं खलु। नैव अहन्व अहन्म इति। अहनम् इत्यत्रापि सम्भवति। अयं विचारः इति भावः। सम्यक्। इति लङ्लकारस्य रूपाणि इमानि उक्तानि। अधुना अग्रे विधिलिङ्लकारः भवति खलु। तत्र कथयति व्याख्यातः। किं कथयति पश्यामः। विधिलिङि हन्यात् हन्याताम् इत्यादीनि रूपाणि भवन्ति इति भावः। हन्यात् हन्यातां हन्युः हन्याः हन्यातं हन्यात हन्यां हन्याव हन्याम एवं भवन्ति। अग्रे उच्यते आशीर्लिङि वधादेशं वक्ष्यन्नाह। वधादेशः वक्ष्यते। अतः कथयति किम् आर्थधातुके इत्यस्ति इत्यधिकृत्य नाम अधिकारसूत्रम् इदं भवति। कथयति इत्यधिकृत्य नाम अदो जग्धिर्लेप्तिकिति इत्यादिविधयः वक्ष्यन्ते इति शेषः। नाम इति अधिकारं कृत्वा अदो जग्धिर्लेप्तिकिति इत्यादयः विधयः अग्रे कथयिष्यन्ते। तदधिकारस्थं सूत्रमाह नाम आर्थधातुके इति द्वैतीकं सूत्रं भवति खलु। द्वितीयाध्यायस्य चतुर्थपादस्य 35 सूत्रं भवति। सत्यं 35 सूत्रं। तत्र 24 सूत्रम् अग्रे भवति। हनोवध मूले उक्तं हनोवधलिङ् इत्यस्ति। हनः इति षष्ठ्यन्तं भवति। वधः इति लुप्तप्रथमाकं भवति। लिङि इति सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति इति अस्ति। कोऽर्थः हन् धातोः स्थाने वधः इति आदेशः भवति यदा आर्धधातुकः लिङ् परतः भवति अथवा आर्धधातुकलिङः विवक्षायां। सम्यक्। लिङि तर्हि वधः देशः भविष्यति। लुङि अपि
वधादेशोदन्तः नैव सूत्रमस्ति आदौ अग्रे लुङि च लुङि इति सप्तम्यन्तं च इति अव्ययपदम् तत्र उच्यते हनो वधादेशः स्यात् लुङीत्यर्थः हन् इत्येतस्य स्थाने वधः इति आदेशः भवति कदा लुङि परतः यदा लुङ्लकारः परतः भवति इति तर्हि आशीलिङ्गे अपि भविष्यति लुङि अपि भविष्यति वधोन्तादेशः वधादेशोदन्तः क्षन्तव्यः वधः मूले उक्तं खलु वधादेशोदन्तः व्याख्यातः कथयति दकारात् अकारः न सुखोच्चारणार्थ इति भावः परन्तु सः तत्र अस्त्येव इति तत्प्रयोजनं तु अनुपदमेव अवधीत् इत्यत्र वक्ष्यते सम्यक् ततः ननु आशीर्लिङि हन् यात् इति स्थिते आर्धधातुके परे कृतस्य वधादेशस्य आशीर्लिङि हन् यात् इति स्थितिः भवति खलु आर्धधातुके परतः लिङाशिषि इत्यनेन आर्धधातुकत्वं खलु उच्यते कृतस्य वधादेशस्य आर्धधातुकोपदेशे एवं खलु अकारान्तत्वाभावात् कथं वध्यात् इत्यत्र अल्लोपः इत्यतः आह विषयसप्तमी इति अवगतः खलु पक्षः उच्यते आर्धधातुके इति विषयसप्तमी नाम हन् यात् इति खलु स्थितिः भवति तर्हि आर्धधातुके परे वध इति आदेशं कुर्मः मानव तर्हि आर्धधातुकोपदेशे अकारान्तत्वाभावात् नाम हन् इति धातुः भवति तस्य अकारान्तत्वं नास्ति कथं वध्यात् इति रूपं स्यात् इत्यत्र अल्लोपः स्यात् इति अकारस्य लोपः कथं स्यात् अतः उच्यते आर्धधातुके इति विषयसप्तमी यत् वध्यात् इत्यत्र वधः इति अकारान्तः आदेशः अस्ति कथयति मूले पश्यन्तु आर्धधातुके इति विषयसप्तमी कथयति तथा च आर्धधातुके विवक्षिते तत्प्रवृत्तेः प्रागेव वधादेशे कृते आर्धधातुकप्रवृत्तिरिति फलितम् इत्यस्ति मानव अतः इति कश्चन विशेषः ततश्च आर्धधातुकोपदेशे वधादेशस्य अकारान्तत्वात् अल्लोपः निरबाधः केन अतो लोपः इत्यनेन तदाह तेनेति तेन आर्धधातुकोपदेशे अकारान्तत्वात् अतो लोपः वध्यात् वध्यास्तां वध्यासु वध्यास्तं वध्यास्ता वध्यासं वध्यास्व वध्यास्म इति एवं रूपाणि अयं यः विचारः अधुनैव कृतः तदर्थं पूर्वं पठितस्य अतो लोपः इत्येतस्य सूत्रार्थस्य स्मरणं नितान्तमपेक्षितम् अन्यथा अत्रत्यः विचारः सूत्राम् अवगन्तुं न शक्यते अस्माभिः पूर्वमपि आर्धधातुके इति अधिकारः षष्ठाध्यायस्थः पठितः आसीत् इति भवन्तः स्मरेयुः अतः अतो लोपः इत्यत्र विशिष्टाः केचन विचाराः पठिताः आसन् तस्य सूत्रार्थः एव विशिष्टः अस्ति भवन्तः स्मरेयुः तत्र उक्तम् आर्धधातुकोपदेशकाले यदा अकारान्तम् आर्धधातुकोपदेशकाले यत् अकारान्तं भवति तस्य अकारस्य लोपः भवति कदा आर्धधातुके परे इत्युच्यते सम्यक् तदेव अत्र उच्यते नाम हन्यात् इत्यत्र आर्धधातुके परे कृतस्य वधादेशस्य आर्धधातुकोपदेशकाले अकारान्तत्वं न भवति अकारान्तत्वाभावात् नाम आर्धधातुकोपदेशकाले आदौ तत्र हन् इति धातुः खलु स्वीक्रियते तथा चेत् आर्धधातुकोपदेशकाले यदि अकारान्तत्वं न भवति तर्हि अतो लोपः इत्यस्य कथं वा प्रवृत्तिः स्यात् अतः तत्र उच्यते विषयसप्तमी अत्र अस्ति अतः समाधानम् उच्यते तथा च आर्धधातुके विवक्षिते तत्प्रवृत्तेः प्रागेव नाम वधः
तत्प्रत्ययः प्रागेव वधादेशे कृते आर्धधातुके विवक्षिते नाम आर्धधातुकसंज्ञकस्य प्रवृत्तेः पूर्वमेव लिङ्गाशिशि आशिशि लिङ्ग आर्धधातुकसंज्ञकः भवति खलु तस्य प्रवृत्तेः पूर्वमेव अत्र वधादेशः क्रियते कृते आर्धधातुकप्रवृत्तिरिति भावः ततः आर्धधातुकस्य प्रवृत्तिः तत्र भवति अतः अकारलोपः अपि भवति तदेव अग्रे उक्तं ततश्च आर्धधातुकोपदेशे वधादेशस्य अकारान्तत्वात् अल्लोपः निर्बाधः अल्लोपः भवत्येव इति भावः तदाह तेनेति मूले उक्तं खलु तेन उपदेशे अकारान्तत्वात् अतोलोपः इति अतः अतोलोपः इत्यत्र यः सर्वोऽपि विचारः कृतः सः सुष्ठु उपस्थितः अस्ति यदि तर्हि अत्रत्यः विचारः नूनमेव स्पष्टतां याति सम्यक् इति कश्चन विशेषः आशीर्लिङ्गि अग्रे मूले कथ्यते आर्धधातुके किं विद्यादौ हन्यात् विधिलिङ्गकारे तु हन्यात् इत्येव अयं तु आशीर्लिङ्गः कश्चन विशेषः ततः विधिलिङ्गकारः अस्ति खलु तत्र हन्यात् हन्यास्तं हन्यासो हन्यास्तं हन्यास्तः हन्यासं हन्यासः हन्यासम् इति पूर्वमेव उक्तानि खलु रूपाणि अतः अत्र नाम अत्र आर्धधातुकपरगत्वं नास्ति अथवा आर्धधातुके विवक्षिते इति विषयः अत्र नास्ति इति कृत्वा सार्वधातुकं विधिलिङ्गकारे भवति तिवादिनाम् अथवा लिङ्गः इति कृत्वा अत्र वधादेशः न भवति इति भावः सम्यक् अग्रे कथयति हन्तेः इति णत्वम् इति कथयति खलु तर्हि तत्र तदेव प्रहण्यात् इति कथयति हन्तेः इत्येव सूत्रं तेन णत्वं भवति इदं सूत्रं च पूर्वम् अस्माभिः पठितमस्ति अल्लोपस्य स्थानिवत्वात् अतो हलादेः इति न वृद्धिः अवधीत पश्यन्तु व्याख्याता कथयति अवधीत् इति कथयति सिचि अल्लोपे कृते वधादेशस्य धकारान्ततया एकाच्त्वेपि आदेशोपदेशे अनेकाच्त्वेन एकाचोपदेशेन गतात् इति निषेधः भावात् सिचः इडागमः भवति सम्यक् अतो हलादेर्लघु इति वृद्धिस्तु न भवति कुतः इति चेत् अचः परस्मिन् पूर्वविधौ इत्यत्र इति अल्लोपस्य स्थानिवत्वात् एतदर्थमेव हि वधादेशस्य अदन्तत्वम् आश्रितम् इदं प्रयोजनं भवति वादः इति आदेशः यः कृतः तस्य अकारान्तत्वम् एतदर्थं तत्र आश्रीयते इत्युच्यते सम्यक् इति द्वौ धातू अस्माभिः परस्मैपदी पठितम् अधुना अग्रे गच्छामः अग्रे कथयति स्वरितेत इति मूले पश्यामः अथ चत्वारः स्वरितेतः इत्युक्तं खलु कथयति उभयपदिन इति फलितं नाम स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इति खलु पठामः अतः उभयपदिनः एते अत्र सन्ति इति एवं खलु ततः कथयति दुष अप्रीताविति अनिट् धातुः अस्ति दुष अप्रीतौ तर्हि परस्मैपदे अपि रूपाणि भविष्यन्ति आत्मनेपदे अपि रूपाणि अत्र भविष्यन्ति तत्र दुष अप्रीतौ न प्रीतिः अप्रीतिः प्रीतिः नाम तृप्तिः एवं खलु तर्हि तत्र द्वेष्टि इति कथयति लट्लकारे प्रथमपुरुषस्य एकवचने परस्मैपदे किं रूपं द्वेष्टि इति कथयति पित्वेन ङित्वा भावात्
लघुपदगुणः इति बहवः। सम्यक्। द्विषति लघुपदगुणः। द्वेषति शप आगच्छति, तस्य तु अधिप्रभृतिभ्यः शपः इत्यनेन लोपः भवति। द्वेषति ष्टुनाष्टुः इत्यनेन ष्टुत्वं द्वेष्टिः इति रूपम्। अग्रे कथयति दुष्टः द्विषन्ति, द्विवचने दुष्टः, बहुवचने द्विषन्ति। अत्र लघुपदगुणः न भवति, यतोहि सार्वधातुकमपि इत्यनेन ङित्त्वं भवति। मध्यमपुरुषस्यापि रूपाणि कथयति व्याख्याता। द्वेक्षी दुष्टः दुष्टा। परन्तु दुष्टः दुष्ट इति न भवेत् खलु, थस् प्रत्ययः अस्ति खलु। ष्टुत्वेन तस्य स्थाने तु ठकारः खलु भवेत्। दुष्टः क्षन्तव्यः, दुष्टः इति भवेत्। अतः अयं दोषः इति सम्यक् कर्तव्यः। द्वेक्षी दुष्टः दुष्टा, द्वेष्मि दुष्वः दुष्मः, एतत् सम्यक् अस्ति। तङि उदाहरति, नाम तङि तत्रापि लटि दुष्टे ङित्वान् न गुणः अस्तु। द्विवचने द्विषाते द्विषते, एवं खलु। ततः द्विक्षे द्विषाते दुड्ढे, द्विषाते इति अस्ति खलु, अत्र आतामिति प्रत्ययः भवति। बहुवचने झ इति प्रत्ययः भवति, वा न वा? तस्य झस्य स्थाने द्विषते इति अस्ति खलु। का प्रक्रिया, का कथम् अदादेशः भवति वा? द्विष अत्, झस्य अत्, आत्मनेपदेष्वन्यतरस्याम् इति वा? अतः द्विष अत् कोऽर्थः आत्मनेपदेष्वन्यतरस्याम् इत्यस्य, तेन न स्यात्, यतोहि तत्तु अन्यतरस्याम् इति विषयः अस्ति। आत्मनेपदेष्वनतः इति अस्ति सूत्रं, पूर्वं पठितमस्माभिः। आत्मनेपदेषु अनतः अङ्गात् परस्य झस्य अत् स्यात् इति सूत्रार्थः। अतः अदादेशः भवति एत्वं दुषते इति रूपं। मध्यमपुरुषस्य रूपाणि कथयति द्विक्षे द्विषाथे द्विढ्वे, एवं खलु। ततः द्विषे द्विष्वहे दुष्महे इति लटि आत्मनेपदपक्षे रूपाणि। अग्रे लकारः भवति लिट् लकारः। मूले किं कथयति अग्रे? द्वेष्टा इति कथयति, परन्तु ततः पूर्वं लिटोपि रूपाणि अत्र अस्माभिः वक्तव्यानि खलु। अतः परस्मैपक्षे द्विद्वेष द्विद्विषतुः द्विद्विषुः, द्विद्वेषिथ द्विद्विषथुः द्विद्विषा, द्विद्वेष द्विद्विषिव द्विद्विषिम, एवं खलु इति परस्मैपदपक्षे। आत्मनेपदपक्षे दिद्विषे दिद्विषाते दिद्विषिरे दिद्विषे दिद्विशिषे दिद्विषाथे दिद्विषिध्वे दिद्विषे दिद्विषिवहे दिद्विषिमहे इति इमानि रूपाणि तत्र भवन्ति। सम्यक्। ततः लुटः रूपं मूले प्रदत्तमस्ति, पश्यामः वयं द्वेष्टा इत्यस्ति। व्याख्याता तु तत्र लृटः विषयम् अग्रे आरभमाणः अस्ति। अस्तु, तर्हि प्रश्नपदपक्षे द्वेष्टा द्वेष्टारो द्वेष्टारः द्वेष्टासि द्वेष्टास्थः द्वेष्टास्थ द्वेष्टास्मि द्वेष्टास्वः द्वेष्टास्मः। आत्मनेपदपक्षे द्वेष्टा द्वेष्टारो द्वेष्टारः द्वेष्टासे द्वेष्टासाथे द्वेष्टाध्ये द्वेष्टाहे द्वेष्टास्वहे द्वेष्टास्महे इति इमानि च रूपाणि भवन्ति। सम्यक्। ततः अग्रे लृट् लकारः भवति। लृट् लकारे कथयति व्याख्या षडोः कहसि इति षस्य कत्वं मत्वा आह द्वेक्ष्यति। परस्मैपदपक्षे द्वेक्ष्यति द्वेक्ष्यतः द्वेक्ष्यन्ति द्वेक्ष्यसि द्वेक्ष्यथः द्वेक्ष्यथः द्वेक्ष्यामि द्वेक्ष्यावः द्वेक्ष्यामः।
आत्मनेपदपक्षे द्वेक्ष्यते द्वेक्ष्येते द्वेक्ष्यन्ते द्वेक्ष्यसे द्वेक्ष्येते द्वेक्ष्यध्वे द्वेक्ष्ये द्वेक्ष्यामहे द्वेक्ष्यामहे। समीचीनम्। मूले लोटः रूपं कथयति। प्रथमपुरुषस्य एकवचने कथयति द्वेष्टु द्विष्टात् तातङि गुणः न भविष्यति ङित्वात्। द्वेष्टु दुष्टात् दुष्टां द्विषन्तु इति प्रथमपुरुषस्य रूपाणि। मध्यमपुरुषस्य एकवचनस्य रूपं कथयति मूले द्विड्ढि। कथं सिद्धिः व्याख्याता कथयति हेर्धि नाम द्विषद्धि शस्यजष्ट्वेन डः केन व्रश्च सृज मृज इत्यादिनः एवं खलु। अतः नैव किं कथति शस्यजष्ट्वेन डः का स्थितिः अस्ति द्विषधि झलां जश् झषि झलवर्णे आगच्छति वा श आम् झलां जश् डकारः जश् मध्ये भवति झष् परतः अस्ति वा धकारः जभञ् घटधश् एवमस्ति सत्यम्। अन्यथा झलां जषोन्ते इति तु न भवति व्रश्च इति तु न तेन तु षत्वं विधीयते एवं खलु। तर्हि जष्ट्वेन डः अग्रे कथयति ष्टुत्वेन ढः का स्थितिः जायते द्विष ड प्रत्ययः भवति सिपः स्थाने हि हे स्थाने धि तस्य धकारस्य षकारस्य डकारः द्विड् ढि ष्टुत्वेन ढ नाम धकारस्य डकारः द्विड् ढि मेलनेन द्विड्ढि इति रूपं भवति इति भावः। सम्यक्। दुष्टात् इति पूर्वत् दुष्टं दुष्टा इति मध्यमपुरुषः सम्पन्नः। उत्तमपुरुषस्य एकं रूपं मूले प्रदत्तं वर्तते द्वेषाणि इति। तत्र कथयति व्याख्याता आटः पित्वेन ङित्वाभावात् गुणः इति। द्वेषाणि कथयति षात् परत्वान् णत्वं केन अडपुवाङ्गं व्यवाय्य इत्यनेन द्वेषाव द्वेषाम इति परस्मैपदे लोटि। सम्यक्। ततः आत्मनेपदपक्षे कथयति दुष्टां दुष्टां दुषातां द्विषदाम् इति प्रथमपुरुषः द्विक्ष्व दुषातां द्विध्वम् इति मध्यमपुरुषः। ततश्च मूले उक्तमस्ति द्वेषै द्वेषावहै कथयति द्वेषै इति आटः पित्वेन ङित्वा भावात् गुण इति भावः एवं खलु। नाम द्वि इति गुणः भवति तथा एत ऐ इति तु भवत्येव खलु एवं खलु। अतः द्वेषै इति रूपं भवति। अग्रे द्वेषै द्वेषावहै द्वेषामहै इति बहुवचनस्यापि द्रष्टव्यं। सम्यक्। इतः नाम ऐन् लकारः कः सम्पन्नः तत्र लोट् लकारः सम्पन्नः। अग्रे भवति लकारः लङ् लकारः। सम्यक्। लङ् लकारस्य रूपाणि इदानीम् अग्रे द्रष्टव्यानि सन्ति। तत्र कथयति अद्वेड् इति मूले अद्वेट् परस्मैपदपक्षे कथयति लङः तिपु गुणः इकारलोपः का स्थितिः जायते द्विष तिप् द्विष त गुणः अपि कृतः खलु द्वेष त हल्यादिलोपः तकारस्य लोपः द्वेष इत्येव अवशिष्यते। वावसाने इति झलाञ्झषि इति च जष्टुचर्तुः इति भावः। सम्यक्। अडागमः अपि भवति। अतः अद्वेड् इति रूपद्वयम्। द्विवचने अद्विष्टाम् इति रूपं भवति। बहुवचने कश्चन विशेषः उच्यते। सम्यक्। तदर्थं सूत्रमस्ति अग्रे किं द्विषश्च इति। सम्यक्। तत्र द्विषः इति पञ्चमी विभक्तेः एकवचनान्तं भवति।
च इति अव्ययपदं भवति। ततः प्रकृते किं किम् अनुवर्तते इति कथयति व्याख्याता। झेर्जुस् इति नाम शाकटायनस्य इति च अनुवर्तते इति अभिप्रेत्य शेषपूर्णेन सूत्रं व्याचष्टे। लङो झेरिति लङो झेर् जुस् वा स्यात्, शाकटायन मतपूर्वकं विकल्पः अत्र उपस्थितः भवति। सम्यक्। अतः लङः झेः जुस् भवति इत्युच्यते। तर्हि अद्विषुः इति रूपं भवति जुसादेशपक्षे। सम्यक्। कथं अद्विषन् इति मूले अस्ति खलु। नाम द्विषादेशः यस्मिन् पक्षे न भवति, झोन्तः यस्मिन् पक्षे भवति तत्र अद्विषन् संयोगान्तरोपादिकं कृत्वा अद्विषन् इति रूपं भवति इति भावः। मध्यमपुरुषस्य रूपाणि व्याख्याता कथयति अद्वेट् अद्विषम् अद्विष्टा, अद्वेट् अद्विष्टम् अद्विष्टा। प्रथमपुरुषस्य द्विवचने तु अद्विष्टाम् इत्यासीत् खलु, मध्यमपुरुषस्य द्विवचने अद्विष्टं, बहुवचने अद्विष्टा। उत्तमपुरुषस्यापि कथयति अद्वेषम् अद्विष्व अद्विष्म इति इमानि रूपाणि। सम्यक्। इति तु परस्मैपदपक्षे। आत्मनेपदपक्षे न मूले किमपि उक्तं न च व्याख्यायां किमपि उक्तं। व्याख्यातापि विधिलिङ्गे प्रविष्टः साक्षात् अग्रे। अस्तु, वयं वदामः अद्विष्ट अद्विषाताम् अद्विषता, अद्विष्टाः अद्विषाताम् अद्विध्वम् इति एवम् अद्वेष्व अद्विष्व अद्विष्म इत्यादीनि अस्माभिः परस्मैपदे उक्तानि खलु। इदानीम् आत्मनेपदे सन्ति किल। अद्विषि अद्विष्वहि अद्विष्महि इति तत्र आत्मनेपदपक्षे रूपाणि लङ्लकारे अत्र भवन्ति इति विशेषः। अधुना अग्रे विधिलिङ्लकारः वर्तते, तत्र कथयति व्याख्याता विधिलिङ्गे परस्मैपदे आह दुष्यात् इति मूले अस्ति खलु। दुष्यात् दुष्यातां दुष्युः इत्यादि। दुष्यात् दुष्यातां दुष्युः दुषीत् नैव दुष्युः इति खलु। दुष्याः दुष्यास्तं दुष्या, दुष्याः दुष्यातं दुष्यात, दुष्यां दुष्याव दुष्याम, एवं खलु इति विधिलिङ्लकारे। आत्मनेपदपक्षे तनि आह द्विषीत इति मूले पश्यन्तु, द्विषीत इत्यस्ति। तर्हि कथं रूपाणि। द्विषीत द्विषीयातां द्विषीरन्, द्विषीथाः द्विषीयातां द्विषीध्वं, द्विषीय द्विषीवहि द्विषीमहि। विधिलिङ्लकारः न तु आशीर्लिङ्लकारः। आशीर्लिङ्लकारः अधुना आरभ्यते। व्याख्याता कथयति द्विषीत द्विषीयातां द्विषीरन् इत्यादि। अस्तु, अधुना कथयति आशीर्लिङ्गे दुष्यास्ताम् इत्यादि, नाम परस्मैपदपक्षे दुष्यात् दुष्यास्तां दुष्यासुः दुष्याः दुष्यास्तं दुष्यास्त दुष्यासं दुष्यास्व दुष्यास्म। आत्मनेपदी तु तत्र रूपं दत्तमस्ति मूले द्विक्षीष्ट इति। व्याख्याता कथयति तन्याः द्विक्षीष्ट इति कथयति लिङ्सिजावातमपदेषु इति त्वात् गुणः द्विक्षीयास्ताम् इत्यादि। तदेव किमासीत् द्विक्षीष्ट द्विक्षीयास्तां द्विक्षीरन् द्विक्षीष्ठाः द्विक्षीयास्तां द्विक्षीध्वं द्विक्षीय द्विक्षीवहि द्विक्षीमहि इत्येवं रूपाणि भवन्ति। सम्यक्। ततः अग्रे भवति लङ्लकारः। कथयति लुङि परस्मैपदे आह किमाह अद्विक्षत् इति। कथयति शल इहुतः दण्डः सः पूर्वं पठितं नियमं स्मारयति। चेः क्सादेशः भवति खलु। अद्विक्षाम् अद्विक्षन् इत्यादि इत्यादि नाम मध्यमपुरुष उत्तमपुरुषेपि रूपाणि वक्तव्यानि। अद्विक्षः अद्विक्षतम् अद्विक्षत, अद्विक्षम् अद्विक्षाव अद्विक्षाम, एवं रूपाणि। एवं खलु। अग्रे कथयति तनि अपि कथयति रूपाणि अद्विक्षत् अद्विक्षाताम् अद्विक्षन्त इत्यादीनि। अद्विक्षत् अद्विक्षाताम् अद्विक्षन्त
अद्विक्षधाः अद्विक्षाधाम् अद्विक्षद्धम् अद्विक्षि अद्विक्षावहि अद्विक्षामहि इति आत्मनेपदपक्षे रूपाणि लुङि। लृङि परस्मैपदपक्षे कथयति अद्वेक्ष्यत् अद्वेक्ष्यत् अद्वेक्ष्यताम् अद्वेक्ष्यन् अद्वेक्ष्यः अद्वेक्ष्यतम् अद्वेक्ष्यत अद्वेक्ष्यम् अद्वेक्ष्याव अद्वेक्ष्यामः। आत्मनेपदपक्षे अद्वेक्षत अद्वेक्ष्येताम् अद्वेक्ष्यन्त अद्वेक्षथाः अद्वेक्षयथाम् अद्वेक्षध्वम् अद्वेक्षे अद्वेक्ष्यावहि अद्वेक्ष्यामहि इति एवं रीत्या रूपाणि भवन्ति। इति द्विष अप्रीतौ इति धातुगतः कश्चन विशेषः अस्माभिः पठितः। अनिट् अयं धातुः अस्माभिः अत्र लक्षितः। अतः द्वेष्टा द्वेष्टारो द्वेष्टारः इत्यादीनि सर्वाणि रूपाणि दृष्टानि। अग्रे कथयति दुह प्रपूरण इति अस्ति अग्रिमः धातुः। अयमनिट् अनिड् अस्ति अयमपि धातुः। कथयति पयोदोग्धि इत्यादौ प्रकृष्टपूर्णस्य अर्थस्य अनवगमादाः प्रपूर्णं पूर्णाभावः इति। मूले प्रपूर्णं पूर्णाभावः। अयं पाठः क्वचित् पुस्तकेषु न दृश्यते, अतः कोष्टके स्वीकृतः वर्तते। धात्वर्थं बाधते कश्चित्। किमुक्तं पुनः पश्यामः। पयोदोग्धि इत्यादौ प्रकृष्टपूर्णस्य अर्थस्य अनवगमात्, नाम पूर्णार्थः तत्र न गम्यते खलु, अतः प्रपूर्णं पूर्णाभावः इति उच्यते। दुह प्रपूर्णे दोहनम् इति एकः अर्थः। पूर्ण कथयति ऊधः पूर्णप्रतिकूलीभावः इत्यर्थः। एवम् अवगतं वा? ऊधः पूर्णप्रतिकूलीभावः। ऊधः नाम किं? स्त्रीप्रत्ययप्रकरणे पठितं खलु, कुण्डोधनीरूपसाधनवेलायां यत्र क्षीरसञ्चयः भवति गवादीनां स्तनभागे। ऊधः पूर्णप्रतिकूलीभावः, नाम पूर्णस्य तस्य ऊधस्य पूर्णं यद् भवति तस्य प्रतिकूलीभावः कः? न्यूनीकरणं, निष्कासनं तस्य। ऊधसः सकाशात् क्षारणे इति यावत् इतोपि स्पष्टतया कथयति। एवं खलु। ननु प्रपूरणशब्दस्य कुतो अयमर्थः? एवं खलु। इत्यतः धात्वर्थं बाधते कश्चित्। कथयति प्रसिद्धं धात्वर्थं क्वचित् उपसर्गः बाधित्वा अर्थान्तरं नयति इत्यर्थः। प्रपूर्णं नाम अस्य पूर्णम् इत्येव नार्थः, रिक्तार्थः, विपरीतार्थः अस्ति। पश्यन्तु कथं रहस्यम् अस्ति अत्र। पूर्णार्थः इति नास्ति, रिक्तीकरणार्थः अत्र वर्तते। एवं खलु। अतः विशिष्टं व्याख्यानम् अत्र वर्तते, परन्तु सम्यक् अस्ति। अस्तु, इति धात्वर्थविषये उक्तं। धात्वर्थं बाधते कश्चित् नाम कश्चित् उपसर्गः क्वचित् धात्वर्थं बाधते। प्रपूर्णम् इति अर्थः न, रिक्तीकरणं, विपरीतार्थः अत्र वर्तते इति भावः। उपसर्गयोजनबलात् अयम् अर्थः स्वीक्रियते इति भावः। सम्यक्। ततः अग्रे उच्यते दोग्धीति। दोग्धि दुग्धः धोक्षि इत्यादीनि रूपाणि दत्तानि। तत्र क्रमशः सिद्धिं पश्यामः। कथयति दादेर्धातोर्घः इति हस्य घः। दादेर्धातोर्घः एवं खलु। तर्हि घः इति नास्ति खलु, दादेर्धातोर् घ इत्येव अस्ति खलु सूत्रे। पठितं खलु सूत्रं पूर्वं, घः इत्येव। तर्हि का स्थितिः जायते? रूपं किं साधनीयं? दोग्धीति इति हस्य घः। दुह मूलतः स्थितिः का? दुह तिप् शप् आगच्छति, तस्य तु लोपः सर्वत्र अवगन्तव्यः धातुः।
दुहति हस्य घः दुघति झषस्तोदः इति तकारस्य धकारः दुग्धि घस्य जष्ट्वेन गः एवं खलु झलाञ्जसि दुग्धि लघुपदगुणः अपि स्मर्तव्यः दोग्धि इति रूपं प्रथमपुरुषस्य एकवचने लटि आत्मनेपदे सम्पद्यते यतोहि चत्वारः स्वरितेतः इति खलु उक्तम् अतः द्विवचने दुग्धः इति रूपं मूले दत्तमस्ति तत्रापि एवमेव प्रक्रिया प्रत्ययभेदः तावदेव दुग्धः बहुवचने दत्तं दुहन्ति इति बहुवचनस्थं रूपमस्ति इति लटि प्रथमपुरुषः उत्तमपुरुषे कथयति धोक्षीति कथयति हस्य घः एवं खलु दुः सि हस्य घः दुघ् सि दुः इति अस्ति खलु परन्तु भोः पूर्वं दोग्धि इत्येव रूपं खलु दोग्धि सत्यं दकारस्य तु परिवर्तनं नास्ति सम्यक् मध्यमपुरुषस्य एकवचने अस्ति विशेषः हस्य घः का स्थितिः जाता केन दादरधातुर्घः का स्थितिः जाता दोघ् सि चर्त्वेन कः खरिपरजलाञ्चरः स्युः धोक् सि षत्वम् आदेशप्रत्ययोः धोक् षि मेलेन धोक्षि इति रूपं भवति दुग्धः दुग्धा इति मध्यमपुरुषः उत्तमपुरुषे दोह्मि दुह्वः दुह्मः सम्यक् इति लटि परस्मैपदरूपाणि साधितानि आत्मनेपदपक्षे कथयति लटि आत्मनेपदे आह दुग्धे इति इत्यस्ति तत्र दुह ते अर्थात् एत्वं पश्चात् भवति खलु इति कथयति घधगाः कोऽर्थः घ घत्वमर्थात् दादेर्धातुर्घः ध अर्थात् झषस्थोर्धोधः ग अर्थात् झलाञ्झषि दुग्धे इति द्विवचने दुहाते बहुवचने दुहते इति कथयति व्याख्याता इति प्रथमपुरुषः आत्मनेपदपक्षे मध्यमपुरुषे कथयति दुःक्षे अस्ति खलु कथयति हस्य घः दादेर्धातुर्घः दस्य भष् धकारः एकाचोपशोभश्झरन्तसुतुः तेन घस्य कः एवं खलु चर्त्वेन खरिपरजलाञ्चरः स्युः षत्वम् आदेशप्रत्ययोः अतः दुःक्षे इति रूपं भवति द्विवचने दुग्ध्वे इति अस्ति दुःक्षे दुःक्षे इति प्रथमपुरुषस्य एकवचने खलु रूपमिदं द्विवचनस्य रूपमिदं प्रदत्तं वर्तते दुग्ध्वे बहुवचने किं दुहे इति रूपं सम्यक् उत्तमपुरुषे नैव बहुवचनस्य इदं रूपं मूले दत्तम् अस्ति किं दुग्ध्वे तर्हि द्विवचने किं दुहाथे अहमेव भ्रान्तः क्षन्तव्यः पुनः वदामि मध्यमपुरुषस्य रूपाणि दुःक्षे दुहाथे दुग्ध्वे उत्तमपुरुषे दुहे दुह्वहे दुह्महे तावदेव सम्यक् अग्रे एतत् सर्वं व्याख्यात्रापि उच्यमानमस्ति खलु दुहाथे इति द्विवचनस्य उक्तं दुग्ध्वे इति कथयति हस्य घः झष् घस्य गः दुह्वे दुह्महे सम्यक् इति लट्लकारः एतावता सम्पन्नः मूले तावत् इतः अग्रे लुटः नैव लोटः रूपम् उक्तं वर्तते ततः पूर्वं लिडपि अस्ति खलु अतः तत्र कथयति दुदोह दुदुहतुः दुदुहुः इति लिटि परस्मैपदे प्रथमपुरुषः अग्रे कथयति अजन्ताकारत्वाभावात् क्रादिनियमात् नित्यमिट् दुहोहितः दुहः दुदुहथुः दुदुह
दुदोह दुदुहिव दुदुहिम इति परस्मैपदपक्षे आत्मनेपदपक्षे कथ्यते। दुदुहे दुदुहादे दुदुहिरे दुदुहिषे दुदुहाथे दुदुहिध्वे दुदुहिड्वे विभाषेटः। दुहुहे दुहुहिवहे नैव दुदुहे दुदुहिवहे दुदुहिमहे इति एवं रूपाणि। इति लिटः रूपाणि। अत्र कश्चन विशेषः नासीत्, अतः मूले किमपि नोक्तं। प्रक्रियागतः एव विशेषः, सा च पठिता एव अस्ति इति कृत्वा नोक्तम्। अग्रे लुटि परस्मैपदपक्षे दोग्धः दोग्धारो दोग्धारः दोग्धासि दोग्धास्थः दोग्धास्थः दोग्धास्मि दोग्धास्वः दोग्धास्मः। आत्मनेपदपक्षे दोग्धः दोग्धारो दोग्धारः दोग्धासे दोग्धासाथे दोग्धाद्वे दोग्धाहे दोग्धास्वहे दोग्धास्महे। लृटि कथयति अग्रे व्याख्याता परस्मैपदपक्षे धोक्ष्यति धोक्षतः धोक्ष्यन्ति धोक्षसि धोक्षथः धोक्षथः धोक्ष्यामि धोक्ष्यावः धोक्ष्यामः। आत्मनेपदपक्षे धोक्ष्यते धोक्ष्यते धोक्ष्यन्ते धोक्षसे धोक्ष्यते धोक्षद्वे धोक्षे धोक्षावहे धोक्षामहे इति इमानि रूपाणि भवन्ति। ततः लोट्लकारे दोग्धु इति रूपं मूले प्रदत्तं वर्तते। दोग्धु दुग्धात् दुग्धां दुहन्तु। मध्यमपुरुषे एकं रूपं मूले प्रदत्तमस्ति दुग्धी। व्याख्याता अग्रे कथयति दुग्धी दुग्धात् इत्यपि पक्षे कथयति हेर्धि घत्वजष्ट्वे। अग्रे कथयति दुग्धात् घत्तुं घत्तुं केन दादैर्धातुर्घः अपि च जष्ट्वं केन झलान् जष्टसि। अग्रे कथयति दुग्धात् नाम तातङ्गः पक्षे मध्यमपुरुषे दुग्धं दुग्धा इति मध्यमपुरुषे द्विवचने बहुवचने च मध्यमपुरुषे। दोहानि इति मूले रूपं दत्तमस्ति खलु, कथयति दोहानि। आटः पित्वात् अङित्वात् गुणः। दोहाम दोहाम दोहाव दोहाम इति परस्मैपदपक्षे रूपाणि। अग्रे कथयति दुग्धां दुहातां दुहाताम् इति आत्मनेपदपक्षे प्रथमपुरुषरूपाणि। धुक्ष्व इति मध्यमपुरुषस्य एकवचने रूपं भवति। तत्र कथयति घत्तुम् अर्थात् दादैर्धातुर्घः। अग्रे कथयति भष अर्थात् भषो एकाचो भषो भष् झषन्तः दुहोः इति जष्टो चर्तव्य। जष्टुम् अर्थात् झलान् जष्झषि चर्तुम् अर्थात् खरिचा। षत्वम् आदेशप्रत्ययोः इत्यर्थः। अतः धुक्ष्व इति उदाहरणं सिद्धं भवति। उत्तम पुरुषस्य द्विवचने बहुवचने तत्र नैव दुग्धां दुहातां दुहताम् इति प्रथमपुरुषः मध्यमपुरुषस्य एकवचने किं धुक्ष्व। अग्रे कथयति दुहातां व्याख्याता दुग्धम् इति बहुवचनस्य रूपं मूले प्रदत्तम् अस्ति। कथयति हस्य घः झष् घस्य जष्ट्वं सम्यक्। अतः धुक्ष्वम् इति रूपं सिद्धं भवति। दुग्ध्वम् इति दुग्ध्वम् इति बहुवचनं। दोहानि धुक्ष्व दुग्ध्वम्। नैव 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 आत्मनेपदपक्षे मध्यमपुरुषे धुक्ष्व सम्यक् दुग्ध्वम्। तर्हि द्विवचने कथं रूपं दुहाथां तत्तु उक्तमेव सम्यक् इति मध्यमपुरुषस्य रूपाणि। उत्तमपुरुषे कथयति दोहै इत्यस्ति खलु। दोहै कथयति आटः पित्वात् अङित्वात् गुणः इति भावः। दोहावहै दोहामहै इति आत्मनेपदपक्षे लोट्लकारः सम्यक्। अत्र किञ्चित् पूर्वापेक्षया अवधानाधिक्यम् अपेक्षितं प्रक्रियायाम्। अग्रे कथयति लङि परस्मैपदे आह अधोक् परस्मैपदरूपाणि इदानीम् उच्यन्ते। कथं सिद्धिः कथयति तिप् इकारलोपः हल्ङ्यादिलोपः हस्य घः दादैर्धातुर्घः दस्य भष् अर्थात् एकाचो वशो भष् झषन्तः दुहोः घस्य चर्तुविकल्पः केन वावसाने एवं खलु। अधोक् अधोग् इति रूपद्वयं भवति। द्विवचने अदुग्धाम् इति उक्तं व्याख्यात्रा, बहुवचने च अदुहन् इति च उक्तं सम्यक्।
नकारः तत्र हल् रूपः। अस्तु, अग्रे मध्यमपुरुषरूपाणि कथयति। अधोक् इत्येव भवति। अदुग्धमिति द्विवचने, अदुग्ध इति बहुवचने। उत्तमपुरुषस्य रूपाणि कथयति। अदोहं मूले अपि दत्तमस्ति। अदोहम्, अदुह्व, अदुह्म इति परस्मैपदपक्षे रूपाणि। आत्मनेपदपक्षे कथयति। तङस्तङ्याः, तङस्तङि आः, लङस्तङि तत्र किञ्चित् लेखनदोषः जातः। ल अस्ति सः। लङस्तङ्याः नाम लङ् लकारस्य तङि अर्थात् आत्मनेपदपक्षे कथयति। अदुग्धः कथयति हस्यकः अर्थात् तदेव दादेर्धातुर्घः। तकारस्य धः झषस्तोर्धोधः, घस्य गः झराञ्झषि झष्टुम्। अतः अदुग्धः इति रूपं भवति। द्विवचने अदुहातां, बहुवचने अदुहता इति। मध्यमपुरुषस्य एकवचनस्य कथयति व्याख्याता। अदुग्धाः अदुहातां, बहुवचने अदुग्ध्वम् इति रूपं मूले प्रदत्तमस्ति। कथयति हस्य घः दादेर्धातुर्घः इत्यर्थः। तस्य भष अर्थात् एकाचो वशो भष् झषन्तस्य स्तुहोः घस्य गः झलाञ्झषि। अतः किं रूपम्? अधुग्ध्वम् इति रूपं भवति। ततः अदुहि, अदुह्वहि, अदुह्महि इति लङ्लकारस्य परस्मैपदपक्षे रूपाणि। नैव आत्मनेपदपक्षे रूपाणि। परस्मैपदपक्षीयाणि तु उक्तानि एव, इमानि आत्मनेपदपक्षीयाणि रूपाणि भवन्ति। सम्यक्। इति लङ्लकारः भवति। तदनन्तरं मूले साक्षात् लुङ्लकारः उक्तः वर्तते, परन्तु अस्माभिः मध्ये यल्लकारद्वयं भवति तस्य लकारस्यापि रूपाणि अत्र वक्तव्यानि सन्ति। विधिलिङ्लकारः आदौ भवति, तस्य परस्मैपदपक्षे दुह्यात् दुह्यास्तां दुह्यासुः, दुह्याः दुह्यास्तं दुह्यास्ता, नैव दुह्यात् दुह्यातां दुह्युः, दुह्याः दुह्यातं दुह्यात, दुह्यां दुह्याव दुह्याना। आत्मनेपदपक्षे सीयूट् भवति, लिङ्गः सीयूट् इति स्मर्तव्यम्। अतः दुहीत दुहीयातां दुहीरन् दुहीथाः दुहीयातां दुहीभ्रं दुहीय दुहीवहि दुहीमहि। आशीर्लिङ्गे दुह्यात् दुह्यास्तां दुह्यासुः, दुह्याः दुह्यास्तं दुह्यास्तु दुह्यासं दुह्यासु दुह्यास्म। सम्यक्। आशीर्लिङ्गे परस्मैपदपक्षे धूक्षीष्टा इति रूपं। धूक्षीष्ट धूक्षीयास्तां धूक्षीरन् धूक्षीष्ठाः धूक्षीयास्थां धूक्षीध्वम्। द्विक्षीष्ट इति यथा साधितं खलु तद्वत्। धुक्षीय धुक्षीवहि धुक्षीमहि इति। सम्यक्। तद् भष्भावादिकम् अत्र सर्वं द्रष्टव्यम्। एषु विशेषः नास्ति, अतः न तु मूले इमानि रूपाणि उक्तानि, न च तत्र व्याख्यात्रा एव चर्चितानि। अग्रे लुङ्लकारः भवति। लुङ्लकारस्य रूपद्वयं मूले उक्तम्। अधुक्षत् अधुक्षता इति। अतः तत्सम्बन्धीनि रूपाणि अत्र अधुना कथयामः। तत्र व्याख्याता कथयति। लुङै परस्मैपदे आह अधुक्षत्। कथं रूपसिद्धिः कथयति। शल इवोदाहदनिटः क्षः इति क्षः, हस्य घः केन दादेर्धातोर्घः, दस्य झष्, दस्य भष् एकाचो वशो भष् झषन्तस्य स्थोः, घस्य चर्त्वं केन खरिच, षत्वम् आदेशप्रत्यययोः। अतः अधुक्षत् इति रूपं सिद्धं भवति। द्विवचने अधुक्षतां, बहुवचने अधुक्षन् इति एवं रूपाणि। मध्यमपुरुषे अधुक्षः अधुक्षतम् अधुक्षता, उत्तमपुरुषे अधुक्षम् अधुक्षाव अधुक्षाम इति इमानि रूपाणि भवन्ति। सम्यक्। लुङस्तङ्याः अधुक्षता नाम तङि नाम आत्मनेपदपक्षे रूपाणि कथं भवति तत् कथयति। इतः आरभ्य अधुक्षता इति आत्मनेपदपक्षे पक्षादारभ्य वयम् अन्यानि रूपाणि अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हर्दिवम्
तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथिता सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अदादिप्रकरणस्य अस्य अस्माकं क्रमे एषः द्वितीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।